अथ बिन्द्वाकाशस्थलम् यथाकाशो विभुर्ज्ञेयः यथाकाशो विभुर् ज्ञेयः सर्वप्राण्युपरिस्थितः सर्वप्राण्युपरिस्थितः तथात्मेत्युपमाना तदात्मेत्युपमानार्थम् बिन्द्वाकाशस्थलम् विदुः बिन्द्वाकाशस्थलम् विदुः यथै को वायुराख्यातः यथै वा तथात्मा व्यापकः साक्षात् तथात्मा व्यापकः साक्षात् सर्व प्राणि स्वयम् स्वयम् यथा वह्मेयात्मा यथा वह्मे यात्मा, यात्मा सर्वत्रैकोऽपि भासते सर्वत्रैकोऽपि भासते सर्वत्रै तथा शम्भुः समस्तात्मा तथा शम्भुः समस्तात्मा परिच्छेदविवर्जितः परिच्छेदविवर्जितः परिच्छेद विवर्जितः सर्वेषाम् देहिनामन्तः सर्वेषाम् देहिना ते चित्ततोऽयम् प्रकाशते तस्मिन् प्रतिफलत्यात्मा तस्मिन् प्रतिफलत्यात्मा शिवो दर्पणवद् विभुः शिवो दर्पणवद् विभुः के वशीकृतः संवित् एको वशीकृतः संवृत्तः प्रकाशात्मा परात्परः प्रकाशात्मा परात् परः सर्वप्राणि भाति सर्वप्राणि भाति तथापि विभुरुच्यते तथापि विभुरुच्यते एक एव यथा सूर्यः एक एव यथा सूर्य गः ते च सा भाति सर्वगः तथात्मा शक्तिभेदेन तथात्मा शक्तिभेदेन शिवः सर्वगतो भवेत् शिवः सर्वगतो भवेत् इति बिन्द्वाकाशस्थलम्